आत्मानमेव जगतिं पूर्वाणां निरवधगते एकतपामो भवति एकमेव निजगतिं निरवधगते एकभूत्वाकारः अत्यतीयुः शुक्लो भूत्वाग्निरनोत्थाय वर्तिं च यजमानं च हन्यात् वेः स्वाहा इत्याह आहुत्यैवेन पुंसमयति नास्तिमाक्षत्यद्भद्रुग्न यजमानः एकोन्मुखेन यन्ति अध्यनिर्वृत्ति भागधे इमान् संयन्ति एषा वै निरवृत्तिजित् सायामेव दिशि निरवृत्तिं निरवधगते स्वकृतैरिणे जुहोति प्रतरेवाः एतद्वै निरवृत्त्या आयतनं स एवायतने निरवृत्ति आत्मानमेव जगतिं पूर्वाणां निरवधगते एकतपामो भवति एकमेव निजगतिं निरवधगते एकभूत्वाकारः अत्यतीयुः शुक्लो भूत्वाग्निरनोत्थाय वर्तिं च यजमानं च हन्यात् वेः स्वाहा इत्याह आहुत्यैवेन पुंसमयति नास्तिमाक्षत्यद्भद्रुग्न यजमानः एकोन्मुखेन यन्ति अध्यनिर्वृत्ति भागधे इमान् संयन्ति एषा वै निरवृत्तिजित् सायामेव दिशि निरवृत्तिं निरवधगते स्वकृतैरिणे जुहोति प्रतरेवाः एतद्वै निरवृत्त्या आयतनं स एवायतने निरवृत्ति आत्मानमेव जगतिं पूर्वाणां निरवधगते एकतपामो भवति एकमेव निजगतिं निरवधगते एकभूत्वाकारः अत्यतीयुः शुक्लो भूत्वाग्निरनोत्थाय वर्तिं च यजमानं च हन्यात् वेः स्वाहा इत्याह